श्रीधन्वन्तरिस्तोत्रम् विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहम्। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहम्। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं। धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः। निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः। निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात्। धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं। धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदातुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं। धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। विशिष्टरोगौषधबोधभावात् रोगं व्रजाभावविधानवीरं न तत्र यातश्च कदापि मोहं धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गागदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थेषु मैत्रीं करुणां रुजार्ते प्रीतिसुसाध्ये विदधानमेव उपेक्षणञ्चासु मुमुक्षुमर्त्ये धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराणां निजात्मजानामिव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्मः निश्चित्य पथ्येन गदघ्नमस्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनोर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्यैर्बहुभिस्तु भावैः शरीरजातैर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्धसुयोगसङ्गैः निघ्नन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। इति श्रीधन्वन्तरिस्तोत्रं सम्पूर्णम्।